Mahatmyam. So we'll start with the Mangalacharanam. Shuklam Baradaram Vishnum Shashivarnam Chaturbhujam Prasannavadaram Dhyayet Sarva Vignopashantaye. Lakshmi Narayanam Vande Tadbhakta Pravarohiyah Srimadananda Tirthakyo Gurustam Janamamyaham Vede Ramayani Chaiva Purane Bharate Tata Adav Vadye Cha Vishnu Sarvatra Giyate Sarva Vigra Prashavanam Sarva Siddhikaram Param सर्वजीव प्रणेतारं वन्दे विजयदं हरिं सर्वाभिष्ट सर्वाभिष्ट सर्वाभिष्टप्रदं रामं सर्वारिष्टनिवारकं जानकी जानमनिशं वन्दे मद्गुरुवन्दितम् अभ्रमं भृङ्गरहितम् अजडं विमलं सदा आनन्दतीर्थमातुलं भजे तापत्रयापहं भवति यदनुभावात् ईडमूगोऽपि वाग्मी जडमतिरपि जन्तुर्जायते प्राज्ञमौलिः सकलवचनचेतो देवता भारती सा मम वचसि विद्धत्तां सन्निधिं मानसे च मिथ्या सिद्धांत दुर्ध्वांत विद्वंसन विचक्षणः जयतीर्थाख्यतरणिः भासतां नो हृदम्बरे चित्रै पदैश्च गम्भीरे वार्त्यमानैरखण्डितः गुरुभावं व्यजयन्ती भाति श्रीजयतीर्थवाक् श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् श्री वेंकटाचलाधीशं श्रीयाध्यासित वक्षसं श्रितचेतन मंदारं श्रीनिवासं अहं भजे ब्रह्मरुद्रादिवद्यं त्वां भजे वेंकटनायकं निवारयस्वान् अनिष्ठानि साधयिष्ठानि माधव. So we come to the day 4 of the recitation. So before that, a few words about so in the Navama Adhyaya we have got 224 slokas to be recited. Before that, I would discuss about Narayana Pura or Narayana Vana. So the entire episode which you are now reading from perhaps from the last 2 chapters talks about Narayana Pura or Narayana Vana, which is around 30 kilometers from Tirupati. So if you look by Google Maps also, there is something called Narayana Vana. So there is a Kalyana Venkateswara Swami temple there, and which was renovated recently by TTD. And our Samyaminda Tirtha Swamiji also had visited Narayana Vana. There is a belief that the Mulki Vigraha was first in Narayana Vana. From there it went to Bantwal, from Bantwal to Karkal, and then to Mulki. So that is the significance of Narayana Vana. There is a Kalyana Venkateswara Swami temple. So the entire context of what we are reading is in Narayana Vana. So with this introduction, I will ask Yogi to take over. Hari Om. Hari Om. Yes, read. It's not yet come. It's not come. Okay, just a second. Just a second. Has it come? Yes. Okay. Shatananda Vacha Bhojanande Smaran Devi Devan Swakulapujitan Adyo Narayanam Dhyatva Paschat Lakshmim Pitamaham Saraswati Umakanta Umanindra Mataparam Shaji Magniya Madhyamsha Sadarandik पतिनाथ देवान् ऋषिपुत्रीन् राजन् गन्धर्वान् राजसत्तमान् काशीं च विश्वनाथं च बिन्दुमाधवमेव च विष्णुपादं प्रयागं च गोदातीरनिवासिनं नारसिंहं जगन्नाथं पाण्डुरङ्गमहोबिरं पम्बाध्यक्षं विरूपाक्षं श्रीशैलं पुण्यकाननं श्रीवेङ्कटगिरीशं च कालहस्तीश्वरं हरम् घटिकाचल संस्थानं वृन्दाचल निवासिनं वरदं सर्वलोकेशं श्रीरंगं श्वेतरूपिणं कंबगोणाह्यं कृष्णं शांकपाणि महीपते सेतुं रामकृतं राजन् पद्मनाभं जनार्दनं सुब्रह्मण्यकुमाराख्यं मधुसूदन शंकरो चंद्रेश्वरं च गोकर्णं तदा हरिहरो नृप गंगां गोदावरी कृष्णां तुंगभद्रां मलापहां कावेरी कपिलां क्षीरां सुवर्णमुखरीं तदा मूकाम्बिकां भैरवं च कालभैरवमेव च कामाक्षी च विशालाक्षी मत्स्याक्षीमपि सौख्यदां सस्मारलोकभावेन चोवाच मधुरं वचा रमे कोलापुराध्यक्षे पाहि मां परदेशगम् इति स्वकीयभावेन स्मरन्ति धर्मदेवता.
कृत्वा मौक्तिकराशीन् स्त्रीन् मध्यराशीमिचिन्त्यताम् हस्ते दत्त्वां परां यष्टिम् ईश्वेकमनया स्पृश इत्युक्तया तया देव्या मध्यराशी विलोडिते भावसाम्यं ततो ज्ञात्वा प्रहिष्टा वाक्यमब्रवीत् धर्मदेव्युवाच वदेयं कारणं देवी दुहितुस्तेऽङ्गशोषणे आगतपुरुषेणास्याहेन केनाप्युपद्रवा इतः पूर्वदिने कश्चित् पुरुषं तुं तुरगास्थितं दृष्ट्वा मोहवशं जाता कामज्वरसुपीडिता शृणु मातः स्वविस्तारं शपे गुल्मं स्वपुत्रकं भक्तोरं बद्रीवासं मातरं पितरं गुरुं पतिं श्रीवेङ्कटाधीशं कर्तुमिच्छति ते सुता तदा भविष्यति शुभं भागीयं नान्यथा भवेत् स्वात्मानं तु शपेन हि सत्यमित्यवधारया सत्यं वदामि शुश्रोणि ताम्बूलं देहि मेऽङ्गने एदालवङ्गकर्पूरजातिपत्रे सवूकगे नागवल्लीदले युक्तं पुनः देहि वरानने इत्युक्त्वा धरणी देवी ताम्बूलं पुनरप्यदात् पुनरालोचने यन्ती सा पुलिन्दा वाक्यमब्रवीत् योऽसो दुर्गमारूढः पुरुषः पूर्वमागता किरातरूपधारी स साक्षात् मन्मथमन्मथः तं दृष्ट्वा मोहमायाता कामज्वरसुपीडिता दुहिता ते भद्रन्य ततोऽस्या अङ्गशोषणम् पश्चान्त्यर्थं वरारोहे तस्मै सा सम्प्रदीयताम् इत्युक्त्वा धरणी देवी धर्मदेवीं वचोब्रवीत् धरण्युवाच वास्ते गिरातरूपी स दुहितुर्मेऽङ्गशोषका वद तन्नाम किं पत्रे वरदासे तवेप्सितम् इति पृष्टा धर्मदेवी धरणीं वाक्यमब्रवीत् धर्मदेव्युवाच वैकुण्ठस्य हरिः साक्षात् वर्तते वेङ्कटाचले श्रीनिवास इति ख्यातो विद्यावान् धनवान् बली तस्यास्वं तत्सुता बाला ताडयामास चास्मभिः आराम वाननिगडे परितः सहयोतमा अस्मद्भिस्ताडितोऽत्यन्तं विफलः पृच्छतः सखी गौरवाद् राजपुत्रास्तु शमते पुरुषः सतत् इति मे सत्यवचनं दत्त्वा तां सुखमेष्यति अदत्त्वा दुःखमाप्नोषि न मे वाणी मृषा भवेत् अदाने दिनमानेघा म्रियते न हि संशया इति तस्या वचः श्रुत्वा धरणी पुनरब्रवीत् धरण्युवाच किं मां वदसि दुर्भाग्यमसत्यं वामलोचने इति तस्या वचः श्रुत्वा पुनराह मनस्विनी धर्मदेव्युवाच नासत्यं वचनं देवी मयोक्तं पूर्वमेव तत् इति भीता तद्वचनात् राजी वाक्यमथा ब्रवीत् धरण्युवाच अयाचिता मया कन्या कथं देया भविष्यति इति चिन्तापरा राजी धर्मदेवीं वचोब्रवीत् धर्मदेव्युवाच देवघटकान्ते त्वामागमिष्यति काचन अबला बहुवृत्ता च धर्मार्थकुशला भुवि मद्वाक्यविश्वसन्धित्वं राजानं परिचोदय तोण्डमानं च ते भर्तु भ्रातरं संगतं सम्बोध्य साधुमार्गत्वं समाश्रय नृपप्रिये सन्निधो मम सङ्कल्पं कुरु कन्यानिमित्तकम् धरण्युवाच येन केनाप्युपायेन जीविता स्यात् सुता मम सुतां तस्यैव दास्यामि गिरिगौहरवासिना धर्मदेव्युवाच एवं चेते सुता राज्ञी जीविष्यति न संशया पति वर्तते यत्र देवी तत्र व्रजाम्यहम् इत्युक्त्वा तद्वचः सत्यं दृष्टुकामादरा ब्रवीत् धरण्युवाच तदा ते वचनं सत्यं यद्येवं सम्भविष्यति इत्युक्ता सो जगामा निजधामवराङ्गना साभिताम्बाडमित्युक्त्वा निर्जगामपुराद्वहि कक्षे बद्ध्वा सुतं राजन् स्वर्णशर्पं सुकुल्मकं जगामोत्तरमाभ्येत्य पुलिन्दामिथिलेश्वरा पुलिन्दायां गतायां तु धरणी वामलोचना कुल्याकेतनं प्राप्य रुदन्ति वृषदुःखिता किं ते मनोगतं पुत्रीय त्वमिच्छसि तद्वद वचमात्रसमित्रं पुत्रीणामस्ति नन्दिनी किन्तु कार्यमकार्यं वा तन्ममाचक्ष्वभामिनी पूरयामि मनस्थं च किमर्थं तव शोषणम् अभाग्यहं महाभाग्ये विपशपानं करोमि च दिक्स्वासा पराधीना दुःखिता दुरिताभवत् दुःखितां जननीं दृष्ट्वा मन्दमाह मनोगतम्
पद्मावत्युवाच किं वदिष्यामि हे माता सूतिका दुःखमागतम् अथवा पुत्रलाभं किं प्रवदामि निगूढजम् नावृत्ततादृशं किञ्चित् जाता क्वापि तुमे वरे काङ्क्षां सम्प्रदिदामद्य वक्तुं शक्नोमि न स्वयं तदापि तव वक्ष्यामि मातृत्वा शृणु भामिनी पद्मावती कथित भगवत् लक्षण तद्भक्त लक्षणानि त्वया ज्ञाप्तगमं माता पुण्यारामं सखीयुता तत्रायात पुमान् कश्चित् पुराणपुरुषोत्तमा मातः स्मरामि तद्वक्त्रं पुण्डरीकनिवेक्षणं तं विना न हि जानामि सत्यमित्यवधारय चरितं तस्य कृष्णस्य जानन्ति विबुधेश्वराः पातालज्ञासमनुजा न जानन्ति हरिं परम् सत्यं सर्वोत्तमः साक्षात् स एव पुरुषोत्तमा दक्षिणं पणिमाश्रित्य राजते चक्रमुत्तमं तदा सव्ये शङ्खराजो राजते राजवल्लभे यत्खण्डे कौस्तुभं रत्नं श्रुत्यो मकरकुण्डले यस्य चक्रप्रभावेण दग्धा वाराणसीपुरी यस्य शृङ्गध्वनिं श्रुत्वा विद्रवन्त्यसुरादया तद्भक्तलक्षणं वक्ष्ये सुमातसविस्तरं वेदशास्त्रपराये च स्वदाचरणे तथा वेदोक्तं कर्म कुर्वन्ति तद्भक्तानि वैष्णवा शङ्खचक्राङ्किताये च ऊर्ध्वपुण्ड्रधराश्च ये नासत्यवचनाये तु पितृमातृमध्ये स्थिताः तद्भक्तलक्षणं ते तं विना को न जीवति तनयावचरं श्रुत्वा सानन्दा वाक्यमब्रवीत् धरण्युवाच सत्यं वद महाप्राज्ञे प्रमोवादरकारणं पद्मावत्युवाच सत्यं वदामि मातर्यो दृष्टपूर्वो महाप्रभुः तद्दर्शनदियो न जायते देहशोषणं शतान्दुवाच सान्त्वयित्वा सुतां पत्रा भर्तुर्भवनमभ्यगात् परमानन्द भरिता भाग्यसम्पदा पुत्राङ्गशोषं संक्षुब्धं कृष्यत्सन्तापसंयुतम् अवधस्वपतिः प्राप्य पुत्रिकाय विशेषणे कारणं धर्मदेवयुक्तमतस्तस्यान्ति कारणं सर्वं सम्बोधयामास पुत्रा हृद्गतमातरात् धरणीशं प्रति पद्मावती सखिभिः सह बकुलागमनम् एतस्मिन्नेव समये कन्याश्च बहुलान्विताः अभिषिच्याप्यगस्तेशं शङ्खनं ब्राह्मणैः सह संभारात्मिरता ब्राह्मणेषु पुरोहिते राजधानीं समासाद्य भर्तृभवनमभ्ययु समागतां दग्जान् सर्वान् सम्पूज्य विधिपूर्वकं गन्धपुष्पाक्षतादिव वस्त्रालङ्कारभूषणे विप्राशीर्वादमन्त्रे च मार्जयित्वा स्वकासुताम् अभुक्तश्च स्वयं राजा ब्राह्मणानामथान्यया सा भुक्त्वा महाभागा धरणी बहिरागता ददर्शतां महाराज बकुलानुरूपिणीं धर्मदेव्या वच स्मृत्वा तत्समीप उपागमान् पप्रच्छतास्तदा कन्या एतत् वृत्तान्तकोविदाः धरण्युवाच कैषा कस्मादुपायाता पूजेव प्रतिभाति मे पृच्छयतां कन्यका अस्या किमागमनकारणम् एवमुक्ता कन्यकासु धरणीमब्रुवन् सदा कन्यकावुचु वासपन्नगशैलेश स्वामी श्रीवेङ्कटेश्वरा तदा ज्ञाकारिका चिन्नाम्ना बकुलमालिका अनया धरणी देव्या सन्निधो ब्रह्मकिञ्चन कार्यमस्तीति कथितं ततस्तु सहितास्तया वयं प्राप्ता महाभागे तत्समीपमिहाधुना पृच्छतां सैव वृत्तान्तं तदा गमनकारणम् एवमुक्त्वा तु कल्याणी बकुला समभाषता इष्टभद्रे वरारोहे रत्नपीठे सुनिर्मले इत्युक्तानन्दभरिता बकुला तत्र संस्थिता मेने कृतार्थमात्मानं साफल्यं जन्मनोऽपि च धरण्युवाच स्वागतं ते वरारोहे मम पुण्यसमुच्चतं मन्ये कृतार्थमात्मानं सफलं साधु संगमा निर्देष्टव्यं भवत्कर्म तद्य विदधीमहि किमर्थमागमो Yes, माता Yogi, शीघ्रं Yogi, yes, तत्कथयामि up to 75. Okay, Sudashanai. नमस्ते Namaste. बभाषे बकुला भार्यां राज्ञस्तस्य महात्मनः धरणीं प्रति बकुलोक्त स्वागमन कारणं बकुलोवाच
कन्यापेक्षा मुख्य कार्यं पुनः कार्यशतेन किम् मुख्य कार्यं ततः श्रुत्वा बकुलामब्रवीदिदं धरण्युवाच सम्यगुक्तं त्वया देवी वरापेक्षापि वर्तते को वा वरः कश्च देशो गोत्रं नक्षत्रकं च किं जननी तस्य का बाला जनकः को महामते किङ्कुलं च क आचारः जातिर्वा तस्य का वद कुलाचारकथां श्रुत्वा बकुला वाक्यमब्रवीत् बकुलोवाच शृणु राज्ञी सविस्तारं गोत्रं बन्धुजनं तथा देवकी जननी तस्य जनकः शूरनन्दनः निशाकरकुलं तस्य नाम्ना कृष्ण इति स्मृतः वसिष्ठगोत्रे चोत्पन्नः नक्षत्रं श्रवणं तथा आवासो वेङ्कटगिरिः विद्यावान् धनवान् बली बहुलाचार संपन्न पंचविंशतिवार्षिकः पाणिग्रहणकाले तु तं दृष्ट्वा तोषमेष्यसि किमत्र बहुनोक्तेन दर्शनात्ते सुखं भवेत् तद्वृत्तमखिलं श्रुत्वा तामाहानन्दनिर्भरा धरण्युवाच शङ्का जाता वरारोहे मम ते वचनाच्छुभे सभाग्यश्च कुलीनश्च बुद्धिमांश्च युवा बली वाग्मी चोक्तोऽस्य चैतावद् विवाहो न कृतः कुतः सा तद्वचनमाकर्ण्यानपत्यमनुचिन्त्य तं धैर्येण वचनं प्राह धरणीं राजवल्लभां बकुलोवाच कृतवैवाहिको देवी बाल्ये भागीरथी पिता तत्रापत्यमनालोक्य द्वितीयं कर्तुमुद्यतः न दोषमिति विद्धि श्रीनिवासे निरामये तद्वृत्तमखिलं श्रुत्वा समाहूय स्वकं सुतं नृपमाह्वापयामास धरणीपतिमात्मनः एकान्ते राजशार्दूलमिदं वचनमब्रवीत् धरण्युक्ता वियन्नुपकृत पद्मावत्याश्वासनप्रकारः धरण्युवाच कन्यार्थमागता राजन् बकुला वेङ्कटाचलात् सुतं सम्प्रेषयित्वाथ पुरोहितमिहानय वरस्यापि विचार्याशु कुलविद्याबलादिकं गोत्रवृक्षाद्यानुकूल्यं ब्राह्मणैर्वेदपारगैः विचार्य वरवधोश्च योनिनाडी सुसङ्गतिं सर्वं सम्यक् समालोक्य कन्यादानं कुरु प्रभो कन्यार्थमागता साध्वी दुहितुर्विदितं मनः तमेवेच्छति त्वत्पुत्री वेङ्कटाद्रिनिवासिनं धर्मदेवी वचः सत्यं शुभं शीघ्रं विधीयताम् इति पत्न्या वचः श्रुत्वा परमानन्दनिर्भरः आकाशराज उवाच अहो मङ्गलमस्माकं सम्प्राप्तं पूर्वपुण्यतः अभवन् पितरः सर्वे कृतार्था मुक्तिभागिनः तद्वाक्यामृतपानेन रोमहर्षस्तु जायते कदा पश्यामि कल्याणं वधूवरसमागमं सभर्तृकां राजपुत्रीं स्वर्णसिंहासने स्थितां कदा पश्यामि नेत्राभ्यां बन्धुमण्डलमध्यगाम् इत्युक्त्वा भवनं दुहितुर्प्रियः राजा पद्मावतीं प्राह सान्त्वयन् वचसादरात् राजोवाच भद्रे दुःखं मनस्थं ते त्यज शीघ्रमतः परं हृदये तव कल्याणी कापेक्षा वर्तते वद तामद्याहं करिष्यामि नात्र कार्या विचारणा जनकस्य वचः श्रुत्वा जननीं वाक्यमब्रवीत् पद्मावत्युवाच मातस्ते कथितं सर्वं जनकाय वचो मम समाचक्ष्वाद्य संकोचान्न वक्तुं महमुत्सहे पुत्री गिरं विदित्वा सा भर्तारं वाक्यमब्रवीत् धरण्युवाच साधयस्व महाराज विवाहं विधिपूर्वकं विलम्बो नैव कर्तव्यः शुभस्यार्थं शुभानन राजोवाच
तस्मै दास्यामि कृष्णाय श्रीनिवासाय भामिनी इत्याश्वास्य सुतां राजा पुत्रमिन्द्रनिकेतनं प्रेषयामास राजेन्द्र गुर्वागमनकाङ्क्षया विलिख्य पत्रिकां राजा पुत्री कल्याणकारिकां सम्प्रेषयामास तदा स्वपुत्रेण वियनृपः वियन्द्रपाज्ञया धरातलं प्रति बृहस्पत्यागमनम् स गत्वातित्वरेणैव चन्द्रां शत्वाच्च भूमिप अवन्दतानन्दपूर्णो गुरुमिन्द्रस्य च क्षणात् सपत्रं राजपुत्रं च समालोक्यागतं गुरुः प्रतिष्ठाप्यासने तं च तेनानीतां तदा शुभाम् सपपाठ महाराज पत्रिकां शुभसूचिकां तत्क्षणादागमद्राजन् राजानं स पुरोहितः प्राप्तं पुरोहितं नत्वा कृत्वा पूजां यथाविधि कालोचितं वाचयित्वा वन्दमान उवाच सः राजोवाच तवाज्ञया करिष्यामि विवाहं दुहितुर्मम श्रीनिवासस्य सम्बन्धो विदितस्यात्तवानघ कन्यार्थमागता साध्वी विदिते गोत्रनामनि तथापि तव वाक्येन करिष्ये कर्म तन्मुने तराजवचनं श्रुत्वा राजानं प्रत्यभाषत गुरुरुवाच सफलं वृक्षमाश्रित्य बहवो जीविता भुवि तथा वयं हि जीवामः तव भाग्यावलम्बिनः अहं कदाचिदेवात्र समागच्छामि भूतलम् न जानामि ततः सम्यक् शुक आश्रितवान् सदा स जानाति महाराज स्थितिमेतस्य शार्ङ्गिणः अत्रैवोत्तरदिग्भागे क्रोशपञ्चात्मके नृप शुकोऽस्ति व्यासतनयः श्रीनिवासत्परायणः तमाह्वय महाराज शीघ्रं ते पृथिवीपते स वदत्यात्मनः सौख्यं तस्य वृत्तान्तमादितः बृहस्पत्युक्तया वियन्द्रपकृत शुकाह्वानम् एवमुक्तोऽथ गुरुणा भ्रातरं ब्राह्मणप्रियं सन्दिदेश महाराज शुकाश्रममरिन्दम स गत्वा वायुवेगेन रथानादित्यवर्चसा ध्यानयोगादुत्थितं तं दृष्ट्वा शोकमुवाचः तोण्डमान उवाच शृणु तापस शार्दूल वचनं राजभाषितं पद्मावती विवाहार्हा सम्पन्ना गुरुपूजिता श्रीनिवासाय तां कन्यां प्रदातुं काङ्क्षते नृपः युक्तायुक्तविचिन्तायै गुरुमाहूतवानपि तदर्थमेव चाद्यत्वां समाह्वयति भूमिपः युक्तायुक्ते विचिन्त्याथ लेखितुं शुभपत्रिकाम् अवकाशं च कृत्वाद्य गच्छतन्नगरीं प्रति एवमुक्तो महीदेवो महीपालेन भूमिप स सम्भ्रमात् समुत्थाय बिभ्रमन्निव भिन्दन् कमण्डलुं राजन् छिन्दन् कृष्णमृगत्वचं विच्छिद्य मणिमालाश्च स ननर्त महामुनिः मुहूर्तमित्थं राजेन्द्र तद्बुद्धिरवशङ्गता उवाच पश्चाद् राजानं कृष्णद्वैपायनिर्मुनिः श्रीशुक उवाच साधुदितं वाक्यमुदारविक्रमत्वया हरेर्वेङ्कटशैलवासिनः कन्याप्रदानं पुरुषार्थसाधनं समस्तलोकस्य पवित्रकारणम् आकाशराजधिषणौ श्रीनिवासकृपाबलात् महादानपरावित्थं भूयास्ताञ्च दिने दिने इत्याशिषा प्रशस्याथ पद्मतीर्थेव गाह्य च कृत्वा माध्याह्निकीं सन्ध्यां त्यक्त्वा जीर्णं स्वभूषणं स नवानि कुशाग्राणि निकृत्य मुनिसत्तमः किरीटं बन्धयित्वा तैरुत्तमाङ्गनिबन्धनं कवचं कल्पयामास कुशाग्रैः कुसुमैस्तदा तुलसीमणिमालाभिः कण्ठकर्णविभूषितः आपादलम्बिकृष्णत्व कञ्चुकैः समलङ्कृतः अश्वयाने धिरोप्यैनं निनाय सन्द्रपानुजः
तमायान्तं मुनिं दृष्ट्वा चतुरङ्गबलान्वितः पुरोहितं पुरस्कृत्य कुशमूलफलोदकैः समायान्तं नृपं दृष्ट्वा सन्तुष्टो भून्महामुनिः यानादुत्तीर्य राजेन्द्रः साष्टाङ्गं प्रणिपत्यतं गजमारोप्य तं ऋषिं स पुरोहित आदरात् निकेतनान्तर्भवने निवेश्य निधिं मुनीनां निरतं परात्परे सम्पूजयामास विधानवित्तमो विद्यागुरुं ज्ञानगुरुं च नत्वा राजोवाच तापसं परिपप्रच्छ कन्यार्थं स तु भूपतिः पद्मावतीं प्रदास्यामि भवद्भ्याम् अनुमोदितः श्रीनिवासाय कृष्णाय निश्चितो हि मया वरः स तद्वचनमाकर्ण्य राजानं राजसत्तमं शुको ब्रवीद्गिरं पुत्री कारणात् करुणान्वितः पद्मावती परिणयोद्युक्त वियन्द्रपं प्रति शुककृतश्लाघाक्रमः शुक उवाच मा कुरुष्व महाभाग सन्देहं दानकर्मणि धन्योऽसि त्वं महीपाल कुलं पावनताङ्गतं पितरस्त्रिदिवं प्राप्ता नात्र कार्या विचारणा किन्त्वयाचरितं पुण्यं पूर्वजन्मनि भूमिप भगवानरविन्दाक्ष श्रीनिवासः सताङ्गतिः जामातृत्वं समापन्नस्तस्मान्नास्ति तवाधिकः विलम्बो नैव कर्तव्यः शुभं शीघ्रं विधीयताम् वयं धन्याः कृतार्थाः स्मः तव संगेन भूमिप वयं तु तपसाराध्य कन्दमूलफलाशनाः सर्वसङ्गं परित्यज्य न पश्यामोऽत्र तं विभुं सङ्गतेस्तव पश्यामः श्रीनिवासं श्रियायुतं सङ्गतिस्तव भद्रानो भवेज्जन्मनि जन्मनि एवमुक्त्वा स राजर्षिं तूष्णीमास स तापसः शुकवाक्यं ततः श्रुत्वा स राजानन्दनिर्भरः वैयासकेर्वच श्रुत्वा प्रशशंस प्रजापतिः मन्ये कृतार्थमात्मानं व्यासपुत्र नमोऽस्तु ते ग्रहाणां च गतिस्तात तयोर्योगो विचिन्त्यताम् रक्षयोगं गोत्रयोगं पश्य विप्रबलाबलम् इति राज्ञो वच श्रुत्वा सुराचार्यः स सम्भ्रमः छायाशास्त्रविधानज्ञो बकुलां वाक्यमब्रवीत् गुरुकृत पद्मावती श्रीनिवास विवाहयोगाद्यानुकूल्य विचारः बृहस्पतिरुवाच गोत्रं श्रीवेङ्कटेशस्य तन्ममाचक्ष्वभामिनी नक्षत्रं च वरारोहे कथ्यतामिति चाब्रवीत् सा च तद्वचनं श्रुत्वा किञ्चित् कोपान्विताब्रवीत् बकुलोवाच ब्राह्मणाः सत्यसम्पन्नाः कलौ मिथ्याप्रवादिनः ज्ञानवन्तो महाराज न वदन्ति हिताहितं श्रीशुक उवाच अविश्वासात्तु विप्रेषु क्षत्रियाणां वरानने धर्मोऽप्यधर्मतामेति ह्यधर्मो धर्मताङ्गतः तस्मात् त्वया महाभागे कथितव्यं हिताहितं बकुलोवाच नक्षत्रं श्रवणं तस्य गोत्रं वासिष्ठसंज्ञकम् ऊचुः पुरातनामत्स्य कूर्मकृष्णादिरूपिणः राजोवाच गोत्रमत्रेर्महाभाग नक्षत्रं मृगशीर्षकम् सीता सत्यादिरूपाया पद्मावत्या विदुर्बुधाः उभयोर्वचनं श्रुत्वा गुरुर्योगं विचिन्त्य सः हर्षोद्रिक्तमना भूत्वा सत्यमाह महीपतिः गुरुरुवाच नाडीकूटं विशेषेण सूत्रकूटं च भूमिप योनिकूटं चानुकूलं ग्रहाश्च शुभदर्शनाः। शशिकला नमस्ते सर। नमस्ते नमस्ते। सर्वं विचार्य भूपाल स्वार्थभावं समाश्रितः सम्मन्त्र्य बन्धुमित्राद्यै कन्यादानं कुरु प्रभो। एवं गुरुमुखात् श्रुत्वा विचार्याशु विचक्षणः भक्त्या परमया राजा स्वार्यभावं समाश्रितः
ज्ञाति बांधव संबंधी सुरन् मित्र जनैर्व्रतः मंत्रं चकार राजेन्द्रः कन्यादान निमित्तकम् ते सर्वे बन्धुवर्गाश्च राजानं प्रत्यपूजयन् सभाञ्च कारयामास रत्नसिंहासने स्थितः वाचयित्वाथ पुण्याहं कन्या निश्चयकारणात् ताम्बूलं दक्षिणां चादात् पूजयित्वा गणाधिपम् भुजमुद्धृत्य राजेन्द्रः सभामध्ये वचोब्रवीत् राजोवाच पद्मावतीं प्रदास्यामि श्रीनिवासाय शार्ङ्गिने यूयं बन्धुगणाश्चात्र दयां कुरुत मां प्रति प्रतिज्ञामकरोदित्थं कन्यार्थं वेङ्कटेशितुः स चोवाच महाराजो गुरुं चापि गुरुप्रियः राजोवाच किं कार्यं वद विप्रेन्द्रं सङ्कल्पानन्तरं मया राजानमब्रवीद्राजन्नङ्गिरा देवता गुरुः बृहस्पतिरुवाच विलिख्य पत्रिकां राजन् श्रीनिवासाय विष्णवे विप्रं प्रेषय राजेन्द्र तस्यागमनकारणात् स गुरोर्वाक्यमाकर्ण्य राजा गुरुमभाषत राजोवाच किं लेख्यं प्राकृतैर्विद्वन् प्राकृतः शरीरिणः तथापि लेखनीयं यत् तद्ब्रूहि गुरुसत्तम वचनं श्रुत्वा गीष्पतिरादरात् लिखित्वा बोधयामास राज्ञस्तस्य महात्मनः गुरूपदिष्टमार्गेण विलिलेख सपत्रिकाम् श्रीनिवासं प्रति व्यन्द्रपलिखित विवाह पत्रिका प्रकारः अप्राकृतात्राय नित्याय सच्चिदानन्दमूर्तये स्वतन्त्राय द्वितीयाय अनन्तरूपाय शार्ङ्गिणे भक्तप्रियाय भक्त्यैकवेद्योपादेय रूपिणे देवादिदेव पूज्याय वासुदेवाय विष्णवे श्रीनिवासाय कृष्णाय वेङ्कटाचलवासिने सांगैः सर्वैश्च वेदाद्यैः आगमैः सपुराणकैः अवेदितानन्तगुणकर्मणे श्रीधराय ते आशीर्वादं करिष्यामि बन्धुत्वात्ते सुरोत्तम त्वत्पादपद्मसंवीक्षा काम आकाशनामकः त्वदाश्रयं समाकाङ्क्षल्लेखमायामद्य माधव श्रीपुत्रभ्रातृभिः साकं सर्वे कुशलिनो वयम् त्वदनुग्रहमात्रेण वसामोऽत्र हरे पुरे सर्वेषां भवतां क्षेमं पत्रद्वारा निबोधय चैत्रशुक्लत्रयोदश्याम् एतत् पत्रं विलिख्यते कन्यां पद्मावतीं तुभ्यं दास्यामीति मतिर्मम तामङ्गीकुरु गोविन्द विवाह विधिपूर्वकम् शुको वेत्ति गुरुर्वेत्ति हृदयं मम सर्वदा मा कुरुष्वात्र सन्देहं कन्यार्थं पुरुषोत्तम वैशाख शुद्ध दशमी शुक्रवारे शुभे दिने बन्धुभिः सह सम्प्राप्य मामुद्धृत्यानुगैः सह अधिकं लेखनीयं ते किमस्ति पुरुषोत्तम शुको वदति तत्सर्वं तत्सत्यं कुरु केशव इत्याशिषः सन्तु महानुभावते समस्त कल्याण गुणार्णव प्रभो नित्याय सत्याय सुखस्वरूपिणे नमः स्वलोक प्रभवे महात्मने इत्थं लिखित्वा वरपत्रिकां शुभम् आकाशराजो जगदीश सन्निधिं सम्प्रेषयामास शुकं महान्तं सपुत्रमित्रः सह बान्धवानुगः क्रोशमात्रमुपागम्य शुकं वचनमब्रवीत् राजोवाच केन प्रकारेण तस्य चित्तं वशीकुरु कोटिं वाप्यर्बुदं वापि लक्षं वायुतमेव वा दास्यामि द्रव्यनिचयं नात्र कार्या विचारणा एवमुक्तो महीपेन शुकः शेषाचलं प्रति मध्यं गते चित्रभानौ महात्मा समागतस्तत्र शुकस्य शिष्यः हरेर्जनन्यानुगतो विरागी तद्दर्शनाह्लादगताद्भक्लेशः अम्बामवीक्ष्य चायान्ति वेङ्कटाद्रिशिखामणिः
माता न जागता कस्मादिति चिन्तापरोऽभवत्। एतस्मिन्नेव काले तु कृष्णद्वैपायनात्मजम् ददर्श सशिरः पाणिं कृतकार्यविनिश्चयम्। शुकं प्राहाति भक्त्यैव चासनादुत्थितो हरिः। श्रीनिवास उवाच कार्यं मदीयं विप्रेन्द्र पक्वं वा पक्वमेव वा। श्रीशुक उवाच कार्यं तव दया सिन्धो पक्वमेव न संशयः। शुभं वाक्यं ततः श्रुत्वा दण्डवत् प्रणिपत्यतम्। समालिङ्ग्य शुकं कृष्णो भक्त्या हर्षवशं गतः। अतिचित्रचरित्रात्मा शुकमाह महीपते। श्रीनिवास उवाच वदन्ति लोका अनृतान् सहस्रान् विवाहकामा नरजन्मनो ये। ते यान्ति मेधाम किमत्र वाच्यं जगत्कुटुम्बस्य विवाहकामे। नरो विवर्ति स्वसुतं स्वभार्यां स्वजनं गृहम्। ब्रह्माण्डं भवनं विद्वन् ब्रह्मा मन्नाभिसम्भवः। या लक्ष्मीर्मम कल्याणी ये चान्ये मम औरसाः। चतुर्नवतिलक्षं च जीवराशिरसङ्ख्यया। एतेषां रक्षणे दिशा बद्धोऽहं मुनिसत्तम। महाकुटुम्बयुक्तस्य मम कल्याणकारणात् यन्मिथ्या भाषितं राज्ञस्त्वयाद्य मुनिसत्तम। त्वत्कृतस्योपकारस्य प्रतिदातुं न विद्यते। तथापि तव दास्यामि शरीरालिङ्गनं मुने। मच्छरीराद्गरिष्ठं तु न विजानामि ते शुभम्। एवमुक्त्वाङ्गसङ्गं च तस्यादात् पुरुषोत्तमः। त्वदीयपुण्यस्य न पारमीक्षे मदीयसङ्गं तव पुण्यसम्भवम्। त्वया तथा कर्म कृतं यथा पुरा सीतानिमित्तं कृतवान् कपीश्वरः। सीतानिमित्तं यत्कर्म कृतवान् मारुतात्मजः। तस्य तृप्तो महीदेव दत्तवान् सह भोजनं। सत्यलोकाधिपत्यं च सीतावार्तावलम्बिनः। तस्माद्गरिष्ठन्ते कर्म मुने तापसपुङ्गव। एवमुक्त्वा सुभद्राणि वाक्यानि विविधानि च। ततः प्रोवाच भगवान् पक्षे किं भाति भानुवत्। श्रीनिवास सन्निधौ वियन्नृपप्रेषित शुकोक्तविवाहो दन्तः। श्रीशुक उवाच राजराजेन लिखिता पत्रिका पुरुषोत्तम। प्रोक्तं त्वया महाभागपूर्वमेवास्य कारणम्। इत्युक्तः सन्द्रमाकान्तः पत्रिकां शिरसा दधौ। श्रीनिवास उवाच कुशली वर्तते राजा तस्य भार्या पतिव्रता। भ्राता तस्य महाभागः पुत्रस्तस्य विशाम्पतेः। श्रीशुक उवाच सर्वं तु कुशलं तस्य भगवन् भूतभावन। वियन्नृपं प्रति श्रीनिवास विलिखित शुभपत्रिका। एवमुक्तोपपाठात् पत्रिकां पुरुषोत्तमः। पठन् हृष्टमना भूत्वा वाचमूचे रमापतिः। श्रीनिवास उवाच पत्रिका लिख्यते विप्र मया काशन्नृपाय च। त्वद्वाचमनुसृत्यैव राज्ञः प्रीतिविधायिका। त्वत्पृष्ठभागे पुरुहूतमित्रं स्वयं लिलेखात महार्थसंयुतम्। अत्यन्तसंहृष्टमनःप्रसूचकं कृष्णावतारे प्रतिरुग्मिणीमिव। राजाधिराजपूज्याय सुधर्मतनयाय च नमो नमोति भक्त्यैव क्षेममालिख्यते नघ। लिख्यते श्रीनिवासेन शुभविज्ञप्तिगर्भिणी। श्रीमद्राजाधिराजेन्द्र किरीटाघ्रष्टपादुक। अस्मद्बन्धुवरेण्याथ गुणपूर्णः समृद्धिमन्। सुधर्मतनयाकाश नाम्नाशासु सुकीर्तिमन्। नमो नमोऽस्तु ते राजन् श्रीनिवासस्य शार्ङ्गिणः। श्रीनिवासेन बालेन विज्ञप्तिः क्रियते प्रियम्। भवद्भिर्लिखितं दृष्ट्वा सन्तोषो ह्यभवन् मम। वैशाखशुद्धदशमी शुक्रवारे महोत्सवे अङ्गीकरोमि राजेन्द्र कन्यां तव महीपते।
यथा पुरा सागरो मे कन्यां दत्त्वा सुकीर्तिमान् तथा दत्त्वा तु मे कन्यां भवेस्त्वं बहुकीर्तिमान् यथा वै सागरान् राजन् कपिलेन निपातितान् भगीरथो महाराजो गङ्गामादाय तान् पुरा उद्धृत्य कीर्तिमापेदे तथा त्वं राजसत्तम दत्त्वा मे सुभगां कन्यां तव पूर्वोत्तरं कुलम् उद्धृत्य बहुलां कीर्तिं लभस्वेतरदुर्लभाम् लिखितव्यं विशेषेण किं तेऽस्ति नृपसत्तम विशेषज्ञोऽसि धर्मात्मा वेत्ति सर्वं शुको मुनिः इति विज्ञापनं ज्ञेयं मम 212 अजिता श्रीनिवास उवाच अविदित्वा कुलं गोत्रं नाम संस्थानमन्दिरं कथं दास्यति राजेन्द्रः कन्यां तां मे महीसुर श्रीशुक उवाच न कुलं न च गोत्रं तेन जन्म मरणं हरे न जरा न च वृद्धिश्च न च स्थानं न चाश्रयः विडम्बमात्रं गोविन्द कुरुषे पुरुषोत्तम न तेऽपेक्षं कुलं गोत्रं विदितस्य जगत्पतेः मम वाक्याद्वियद्राजः कन्यान्ते सम्प्रदास्यति मम वाक्यात् जगन्नाथ दयां कृत्वा वियन्नृपे यञ्च कन्या गोविन्द स्वीकार्या पुरुषोत्तम पुनः श्रीनिवासाज्ञया शुकस्य वियन्नृप नगरं प्रत्यागमनं पुनस्तुत्वा शुकस्तीव्रं विसृष्टो हरिणा पुनः हरिसन्दर्शनाल्लब्ध हर्षो राजपुरं ययौ गते तु मुनिशार्दूले भगवान् माधवो नृप मातरं सन्ददर्शात् मार्गश्रान्तां वयोगतां बकुलां प्रणिपत्याथ माधवो वाक्यमब्रवीत् श्रीनिवासाय बकुला कथित पद्मावती परिणयोदन्तः श्रीनिवास उवाच अम्बकालविलम्बस्ते किमर्थं कमलानने का तत्र वार्ता नगरे तन्ममा चक्ष्वभामिनी बकुलोवाच साधिता बहुयत्नेन कन्या ते पुरुषोत्तम दैवमेव परं मन्ये पौरुषं नैव कारणम् नारायणाश्रमात् कृष्णधर्मदेवी समागता दैवयोगेन सा भद्रा सम्प्राप्ता राजमन्दिरम् उवाच तां भवद्दान योग्यां कन्यां नृपात्मज कन्यापि त्वदत्तेन तेन्यं सा नैव काङ्क्षति लौकिकम् तयोर्वाक्यं समाकर्ण्य दातुं ते सोऽन्वमन्यत इमां दास्यामहे पुत्रीं वेङ्कटाद्रिनिवासिने इत्थं सङ्कल्पयामास सभामध्ये मुदा नृपः त्वयैव जातमेतद्धि न दैवं भवतः परम् इति मात्रवचः श्रुत्वा किञ्चिद्धास्यमुखो हरिः मातरं प्रतिनन्द्याथ चिन्तयन् वाक्यमब्रवीत् इति श्री भविष्योत्तर पुराणे वैकुंठ स्क्रीन चेंज आईने इति श्री भविष्योत्तर पुराणे वैकुंठगिरि महात्म्ये पद्मावती परिणय निश्चयो नाम नवमोऽध्यायः। श्रीनिवास वेंकटरमण गोविंद गोविंद अथ दशमो श्रीनिवासाज्ञया